या ते धामानि परमाणि यावमाया मध्यमा विश्वकर्मन्नुते मा शिक्षा सखिभ्यो हविषस्वधावस्वयं याजस्वतन्वं वृधानः या ते या ते धामानि ते या ते धामानि परमाणि धामानि ते या ते धामानि परमाणि या परमाणि धामानि ते या ते धामानि परमाणि या अवमाया परमाणि धामानि ते या ते धामानि परमाणि या अवमाया परमाणि धामानि ते या ते धामानि परमाणि या अवमाया मध्यमा यावमाया परमाणि धामानि ते या ते धामानि परमाणि या अवमाया मध्यमा विश्वकर्मन् मध्यमा यावमाया परमाणि धामानि ते या ते धामानि परमाणि या अवमाया मध्यमा विश्वकर्मन्नुता विश्वकर्मन्निति विश्वकर्मन् उत विश्वकर्मन् मध्यमा यावमाया परमाणि धामानि ते या ते धामानि परमाणि या अवमाया मध्यमा विश्वकर्मन्नुता विश्वकर्मन्निति विश्वकर्मन् उतेमा इमोत विश्वकर्मन् मध्यमा यावमाया परमाणि धामानि ते या ते धामानि परमाणि या अवमाया मध्यमा विश्वकर्मन्नुता विश्वकर्मन्निति विश्वकर्मन् उतेमा इमेतीमा शिक्षा सखिभ्यः शिक्षा सखिभ्यो हविषि सखिभ्य इति सखिभ्यः हविषि सखिभ्यः शिक्षा सखिभ्यो हविषि सखिभ्य इति सखिभ्यः हविषि स्वधावो हविषि सखिभ्यः शिक्षा सखिभ्यो हविषि सखिभ्य इति सखिभ्यः हविषि स्वधाव इति स्वधावः स्वयज्ञस्वधावो हविषि सखिभ्यः शिक्षा सखिभ्यो हविषि सखिभ्य इति सखिभ्यः हविषि स्वधाव इति स्वधावः स्वयं यजस्व स्वयज्ञस्वधावो हविषि सखिभ्यः शिक्षा सखिभ्यो हविषि सखिभ्य इति सखिभ्यः हविषि स्वधाव इति स्वधावः स्वयं यजस्व तन्वै यजस्व स्वयज्ञस्वधावो हविषि सखिभ्यः शिक्षा सखिभ्यो हविषि सखिभ्य इति सखिभ्यः हविषि स्वधाव इति स्वधावः स्वयं यजस्व तन्वं वृधानस्तन्वै यजस्व स्वयज्ञस्वधावो हविषि सखिभ्यः शिक्षा सखिभ्यो हविषि सखिभ्य इति सखिभ्यः हविषि स्वधाव स्वधाव इति स्वधावः
स्वयं यजस्व तन्वम् वृधानः वृधान इति वृधानः ॐ नैवेह किञ्चनाग्रासीन्मृत्यो नैवेदमावृतमासीदशनाय याशनाय हि मृत्युस्तन्मनो कुरुतात्मन्वीस्यामिति सोऽर्चन्नजरत्तस्यार्चत आपो जायन्तार्चते वैमेकमभूदिति तादेवार्कस्यार्कत्वम् गग्गाहवा अस्मै भवति य एवमेतदर्कस्यार्कत्वम् वेदा आपो वा अर्कस्तद्यदवाग्शर आसीत् तत्समहन्यत सा पृथिव्यभवत्तस्यामश्राम्यत्तस्य श्रान्तस्य तप्तस्य तेजो रसो निरवर्तनाग्निः सत्रेधात्मानम् यगुरुदादित्यन्तृतीयम् वायुन्द्रुतीयज्ञास एष प्राणस्त्रेधा विहितस्तस्य प्राचीदिक्षिरो शौचा शौचेर्मावधास्य प्रतीचीदिक्पुच्छमसौ च सख्यौ दक्षिणा चोदीचीजपार्श्वेद्योः पृष्ठमन्तरिक्षमुदरमियमुरः स एषोऽप्सु प्रतिष्ठितो यत्र क्वचैति तदेव प्रतिष्ठत्येवम् विद्वान् सोकामय तद्वितीयो महात्मा जायेतेति स मनसा वाचम् मिथुनग् समभवदशनाय मृत्युस्तद्यद्रेत आसीत् स संवत्सरो भवन्नः पुरा ततः संवत्सर आसतमेतावन्तम् कालमभिभः यावान् संवत्सरस्तमेतावतः कालस्य परस्तादसृजत तञ्जातमभिव्याददात् स भानकरोत्सैव भागभवत् स ऐक्षत यदि वा इममभिमग्स्ये खनीयोऽन्नम् करिष्य इति स तया वाचा तेनात्मने सर्वमसृजत यदिदम् किञ्चर्चो यजोग्योष सामानिच्छन्दाग्योषि यज्ञान् प्रजाः पशून् यद्यदेवासृजत तत्तदत्वमध्रियत सर्वम् वा अत्वीति तदितेरदित्वग्गा सर्वस्यैतस्यात्ता भवति सर्वमस्यान्नम् भवति य तददितेरदित्वम् वेद सोकामयत भूयसा यज्ञेन भूयो ययेति सोऽश्राम्यत्स तपोतप्यत तस्य श्रान्तस्य तप्तस्य यशो वीर्यमुदक्रामत्प्राणा वै यशो वीर्यम् तत्प्राणेषूत्क्रान्तेषु शरीरग्श्वयितुमध्रियत तस्य शरीर एव मन आसीत् सोकामयत मेध्यम् मयितज्ञः स्यादात्मन्व्यनेन स्यामिति ततोऽश्वः समभवत्यदश्वत्तन्मेध्यमभूदिति तादेवाश्वमेधस्याश्वमेधत्वमेषः वा अश्वमेधम् वेद य एनमेवम् वेदतमनवरुध्यैवामन्यतज्ञा संवत्सरस्य परस्तादात्मन आलभत पशून् देवताभ्यः प्रत्यौहत् तस्मात् सर्वदेवत्यम् प्रोक्षितम् राजापत्यमालभन्त एषः वा अश्वमेधो य एष तपति तस्य संवत्सर आत्मायमग्निरर्कस्तस्य मे लोका आत्मानस्तावेतावर्काश्वमेधौ सो पुनरेकैव देवता भवति मृत्युरेवाप पुनर्मृत्युञ्जयति नैनम् मृत्युराप्नोति मृत्युरस्यात्मा भवत्येतासाम् देवतानामेको भवति ॐ पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ सामवेद पारायण भासः सामवेदो हयाननः अक्षमालान्वितो दक्षे